भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करद्धिया वाय्वश्चारश्चपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसूदरीः। पुत्रवत्पाजमे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः। पुत्रवत्पाजमे सुता अपास्पृष्ट्यमपारक्षः अपास्पृष्ट्यमपारघम् अपाघ्रामपचावर्त्यम् अपदेवीहृतो हिता वज्रम् देवीरजीतागुश्च भुवनम् देवसूवरीः। आदित्यानदिम् देवी योनिनार्धमुदीशत शिवानश्चन्तमा भवन्तु दिव्या आप ओषधयः। सुमृडीका सरस्वती माते व्योमसन्दृशी स्मृतिः प्रत्यक्षवैदिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतम् कालविशेषणम् नरीव प्रभवात् काचित् अक्षय्यात् यथा ताम् नद्योऽभिसमाहन्ति सोरुस्सती न निवर्तते। एवम् नानासमुत्थाताः कालाः संवत्सरविस्तृताः अनुशश्च महशश्च सर्वे समभजन्त्रितम् सतैः सर्वैः समाविष्टः ऊरुः न निवर्तते। अधिसंवत्सरम् विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते। संवत्सरप्रत्यक्षेन नाधिसत्तः प्रदृश्यते। पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणम्।